दुर्गास्तोत्रम् या देवी सर्वभूतेषु बुद्धिरूपेण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेभ विधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शुक्तिरूपिण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रोद्धारूपेण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णरूपेण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्थितिरूपिण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण समस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपिण समस्थिता नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु शुक्तिरूपिण समस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपिण समस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः नमस्तस्यै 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 नमो नमः